जय श्रीमन्नारायण। जय श्रीमन्नारायण। ओम मातृदेवो भव। ओम मातृदेवो भव। ओम पितृदेवो भव। ओम पितृदेवो भव। ओम आचार्यदेवो भव। ओम आचार्यदेवो भव। ओम श्रीकृष्ण परब्रह्मणे नमः। ओम श्रीकृष्ण परब्रह्मणे नमः। अथ श्रीमद्भगवद्गीता अथ श्रीमद्भगवद्गीता षोडशोऽध्यायः। षोडशोऽध्यायः। दैवासुर सम्पद्विभागयोगः। सम्पद्विभागयोगः। श्रीभगवानुवाच श्रीभगवानुवाच अभयं सत्त्वसंशुद्धिः अभयं सत्त्वसंशुद्धिः ज्ञानयोग व्यवस्थितिः व्यवस्थितिः दानं दमश्च यज्ञश्च दानं दमश्च यज्ञश्च स्वाध्यायः स्वाध्यायः तप आर्जवम्। अभयं सत्त्वसंशुद्धिः ज्ञानयोगव्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायः तप आर्जवम्। अहिंसा सत्यमक्रोधः त्यागः शान्तिः अपैशुनम् दयाभूतेषु अलोलुप्त्वम् मार्दवम् ह्रीरचापलम्। अहिंसा सत्यमक्रोधः त्यागः शान्तिरपैशुनम् दयाभूतेष्वलोलुप्त्वम् मार्दवम् ह्रीरचापलम्। तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत। तेजः क्षमा धृतिः शौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत। दम्भः दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानञ्च अभिजातस्य पार्थ सम्पदम् आसुरीम्। दम्भो दर्पोऽभिमानश्च क्रोधः पारुष्यमेव च अज्ञानञ्चाभिजातस्य पार्थसम्पदमासुरीम्। दैवी सम्पद् विमोक्षाय निबन्धाय आसुरीमता मा शुचः सम्पदं दैवीम् अभिजातोऽसि
पाण्डव पाण्डव दैवी सम्पद्विमोक्षाय निबन्धाय आसुरीमता मा शुचः सम्पदं दैवीम् अभिजातोऽसि पाण्डव द्वौ भूतसर्गौ द्वौ भूतसर्गौ लोकेऽस्मिन् लोकेऽस्मिन् दैवासुर एव च दैवासुर एव च दैवो विस्तरशः दैवो विस्तरशः प्रोक्तः प्रोक्तः आसुरम् आसुरं पार्थ पार्थ मे शृणु मे शृणु द्वौ भूतसर्गौ लोकेऽस्मिन् दैवासुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु प्रवृत्तिं च प्रवृत्तिं च निवृत्तिं च निवृत्तिं च जना जना न विदुरासुराः विदुरासुराः न शौचं न शौचं नापि चाचारः नापि चाचारः न सत्यं न सत्यं तेषु विद्यते तेषु विद्यते प्रवृत्तिं च निवृत्तिं च जना न विदुरासुराः न शौचं नापि चाचारः न सत्यं तेषु विद्यते असत्यं सत्यम् अप्रतिष्ठन्ते प्रतिष्ठन्ते जगदाहुः जगदाहुः अनीश्वरम् ईश्वरम् अपरस्परसम्भूतं परस्परसम्भूतं किमन्यत् मन्यत् कामहैतुकम् कामहैतुकम् असत्यम् अप्रतिष्ठन्ते जगदाहुरणीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैतुकम् एतां दृष्टिम् एतां दृष्टिम् अवष्टभ्य अवष्टभ्य नष्ट नष्टा आत्मानः आत्मानः अल्पबुद्धयः अल्पबुद्धयः प्रभवन्ति प्रभवन्ति उग्रकर्माणः उग्रकर्माणः क्षयाय जयाय जगतो हिताः जगतो हिताः एतां दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्ति उग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य काममाश्रित्य दुष्पूरं दुष्पूरं दम्भमान कुम्भमान मदान्विताः मदान्विताः मोहात् मोहात् गृहीत्वा गृहीत्वा असद्ग्राहान् असद्ग्राहान् प्रवर्तन्ते प्रवर्तन्ते अशुचिव्रताः शुचिव्रताः काममाश्रित्य दुष्पूरं दम्भमानमदान्विताः मोहात् गृहीत्वा असद्ग्राहान् प्रवर्तन्ते शुचिव्रताः चिन्ताम् चिन्ताम् अपरिमेयाञ्च परिमेयाञ्च प्रलयान्ताम् प्रलयान्ता उपाश्रिताः उपाश्रिताः कामोपभोगपरमाः कामोपभोगपरमाः एतावत् एतावत् इति निश्चिताः इति निश्चिताः चिन्तामपरिमेयाञ्च प्रलयान्तामुपाश्रिताः कामोपभोगपरमाः एतावत् इति निश्चिताः
आशापाश आशापाश शतैर्बद्धाः तैर्बद्धाः कामक्रोध कामक्रोध परायणाः परायणाः ईहन्ते इहन्ते कामभोगार्थम् कामभोगार्थम् अन्यायेन न्यायेन अर्धसञ्चयान् अर्थसञ्चयान् आशापाशशतैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्धसञ्चयान् इदमद्य इदमद्य मया लब्धम् मया लब्धम् इमं प्राप्स्ये इमं प्राप्स्ये मनोरथम् मनोरथम् इदमस्तीदमपि मे इदमस्तीदमपि मे भविष्यति भविष्यति पुनर्धनम् पुनर्धनम् इदमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया सो मया हतः शत्रुः हतशत्रुः हनिष्ये च हनिष्ये च अपरानपि अपरानपि ईश्वरोऽहम् ईश्वरोऽहम् अहं भोगी अहं भोगी सिद्धोऽहम् दोऽहम् बलवान् सुखी बलवान् सुखी असौ मया हतः शत्रुः हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योभिः आद्योभिः जनवानस्मि जनवानस्मि कोऽन्योऽस्ति पुण्योऽस्ति सदृशो मया दृशो मया यक्ष्ये यक्ष्ये दास्यामि दास्यामि मोदिष्ये मोदिष्ये इत्यज्ञान यज्ञान विमोहिताः विमोहिताः आढ्योऽभिजनवानस्मि कोऽन्योऽस्ति सदृशो मया यक्ष्ये दास्यामि मोदिष्ये इत्यज्ञानविमोहिताः अनेकचित्ता अनेकचित्ता विभ्रान्ताः विभ्रान्ताः मोहजाल मोहजाल समावृताः समावृताः प्रसक्ताः सक्ताः कामभोगेषु कामभोगेषु पतन्ति पतन्ति नरकेषु च नरकेषु च अनेकचित्तविभ्रान्ताः मोहजालसमावृताः प्रसक्ताः कामभोगेषु पतन्ति नरकेषु च आत्मा आत्मा सम्भाविताः सम्भाविताः स्तब्धाः स्तब्धाः धनमान मनमान मदान्विताः मदान्विताः यजन्ते यजन्ते नामयज्ञैस्ते नामयज्ञैस्ते दम्भेन दम्भेन अविधिपूर्वकम् अविधिपूर्वकम् आत्मसम्भाविताः स्तब्धाः धनमानमदान्विताः यजन्ते नामयज्ञैस्ते दम्भेनाविधिपूर्वकम् अहङ्कारम् अहङ्कारम् बलं दर्पं बलं दर्पं कामं क्रोधं च कामं क्रोधं च संश्रिताः संश्रिताः मामात्मा मामात्मा परदेहेषु परदेहेषु
प्रद्विषन्तः प्रद्विषन्तः अभ्यसूयकाः अभ्यसूयकाः अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिताः मामात्मपरदेहेषु प्रद्विषन्तोऽभ्यसूयकाः तानहं द्विषतः क्रूरान् द्विषतः क्रूरान् संसारेषु नराधमान् क्षिपामि अजस्रम् अशुभान् आसुरीष्वेव योनिषु तानहं द्विषतः क्रूरान् संसारेषु नराधमान् क्षिपामि अजस्रमशुभान् आसुरीष्वेव योनिषु आसुरीं योनिमापन्नाः मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्ति अधमां गतिम् आसुरीं योनिमापन्नाः मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्ति अधमां गतिम् त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामक्रोधः तथा लोभः तस्मात् एतत् त्रयं त्यजेत् त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामक्रोधस्तथा लोभः तस्मातेतत्त्रयं त्यजेत् एतैः विमुक्तः कौन्तेय तमोद्वारैः त्रिभिर्नरः आचरति आत्मनश्रेयः ततो याति परां गतिम् एतैर्विमुक्तः कौन्तेय तमोद्वारैस्त्रिभिर्नरः आचरति आत्मनश्रेयः ततो याति परां गतिम् यः शास्त्र विधिं उत्सृज्य वर्तते कामकारतः न स सिद्धिम् अवाप्नोति न सुखं न परां गतिम् यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिम् तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्य व्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुम् इहार्हसि तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि इति श्रीमद्भगवद्गीतासु
श्रीमद्भगवद्गीतासु उपनिषत्सु उपनिषत्सु ब्रह्मविद्यायां ब्रह्मविद्यायां योगशास्त्रे योगशास्त्रे श्रीकृष्णार्जुनसंवादे कृष्णार्जुनसंवादे दैवासुर दैवासुर सम्पद्विभाग सम्पद्विभाग योगो नाम योगो नाम षोडशोऽध्यायः। षोडशोऽध्यायः। ॐ मातृदेवो भव, ॐ मातृदेवो भव, ॐ पितृदेवो भव, ॐ पितृदेवो भव, ॐ आचार्यदेवो भव, ॐ आचार्यदेवो भव, ॐ श्रीकृष्ण श्रीकृष्ण परब्रह्मणे नमः। परब्रह्मणे नमः। श्रीमन्नारायण श्रीमन्नारायण करिष्ये वचनं तव। करिष्ये वचनं तव। सर्वं श्रीकृष्णार्पणमस्तु। सर्वं श्रीकृष्णार्पणमस्तु। जय श्रीमन्नारायण। श्री